रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एधिपथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे। ॐ रुद्ध्या स्म हव्यैर्नमसोपसद्यः
मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्यः मित्रं देवमित्रधेयं नोऽस्तु
अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे ॐ रुद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवमित्रधेयं नोऽस्तु अनुराधान् हविषा वर्धयन्त शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एदि पथिभिर्दैवयार्णैः हिरण्यैर्विततैरन्तरिक्षे